भगवत गीता हरे कर्म अध्याय अर्जुन विषाद योग रुद्रष्ट उवाच धर्म क्षेत्रे कुरुक्षेत्रे समवेतायुस्तवः मम का पाण्डवाश्चैव किम कुर्वत संजयां संजय उवाच दृष्ट्वा तु पाण्डवानेकं व्यूढं दुर्योधनस्तदा आचार्यं प्रसंगम्य राजा वचनमब्रवीत् पक्षेकं पाण्डुपुत्राणाम् आचार्यं तीमचं व्यूढं द्रुपदपुत्रेणां कलशिष्येन धीमता अत्र शूरा महेश्वासा भीमार्जुनसमायुधि युयुधानो विराटस्य द्रुपदस्य महारथः दुष्टकेतस्य कीटानः काशीराजस्य वीर्यवान् पुरजित् कुन्तीभोजस्य सर्भ्यस्य नरपुङ्गवः युधामन्यस्य विक्राता उत्तमजस्य वीर्यवान् सौभद्रो द्रौपदेयस्य सर्य एव महारथः अस्माकं तु विशिष्टाये तानि बोधज्योतमा नायका मम सैन्यस्य सन्यादां तन्वीते भवान् भीष्मस्य कर्णस्य कृपस्य समितिञ्जयः अश्वद्धामाविकर्णस्य सौमदुस्तदैव च अन्ये च महाक्षूरा मदद्देयक्ति जीवितः नानाशस्त्रप्रहरणाः सर्वे युद्धमहारथः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षिताम् पर्याप्तं तु इदमेतेषां बलं भीमाभिरक्षिताम्